सद्यो जातं प्रपद्यामि त्यावाहयामि सद्यो जाताय वै नमो नमः आसनं समर्पयामि भवे भवेनापाद्यं समर्पयामि अतिभवे भवस्वमाम् अर्घ्यं समर्पयामि भवोद्भवाय नमः आचमनीयं समर्पयामि वामदेवाय नमः स्नानम् ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यव उतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या दैश शिवतमा शिवं बभूवते धनुः शिवा शरव्या जातवतया नो रुद्रमृडया या ते रुद्रशिवा तनोरघोरा पापकाशिनी गजानस्तनुवा शन्तमया गिरिशन्ताभिजागसीः या विशङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रदाम् कुर्माहि पुंसीः पुरुषम् जगतो शिवेन वचसा त्वा गिरिशाच्चा वदामसि यथा नः सर्वमिज्जगत यक्ष्मपुंसुमना असतो अध्यवोचत विवक्ता प्रथमो देव्योऽभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्सु मङ्गलः ते क्षेमागो रुद्राभिरो दिक्षुश्रिताः सहस्रशो वै शाकुं हेडयीमहे असौ योपसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्तिरोज्या याश्च देहस्तैषवः पराता भगवो वप अवदत्यधनुस्त्वगुं सहस्राक्षशते सुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यन्धनः कवर्तिरविशल्यो मानवागुम्भुता अनेशन्नस्येष आभुरस्य निषङ्गतिः याते दुर्मेधस्तमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने हरिते धन्वनो हेतिरस्मान् ऋणक्तु विश्वरः अथो यनिषधिस्तवारे अस्मन्निधेहितम् नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिषीमते पथीनां पतये नमो नमो बभ्रुजाय विद्याधिनेन्नानां पतये नमो नमो हरिकेशायुपरीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय दामिने क्षेत्राणां पतये नमो नमः सूताय हंस्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वालिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते भक्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिनां व्याधिनीनां पतये नमो नमः क्रकुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिनैषु धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निजेरवे परिचरायारण्यानां पतये नमो नमः सुखाभिभ्यो जिघाकुं सभ्यो विष्णदां पतये नमो नमो शिवभ्यो नक्तञ्चरभ्यः पतये नमो नमः उष्णीशिरे गिरिधराय कुलञ्चानां पतये नमो नमः ईशवभ्यो धन्वादिभ्यश्च वो नमो नमः धन्वानेभ्यः प्रतिरधारेभ्यश्च वो नमो नमः यच्छेभ्यो विसृजेभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः सीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वभ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमो गणाभ्यस्तृगुहतेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्माणेभ्यश्च वो नमो नमः पुञ्जिष्टे एभ्यो निषादेभ्यश्च वो नमो नमः युषकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय दिगन्धाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च धन्वने च नमो गिरिशाय च दिविष्टाय च नमो मेढुस्तमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरसेरसे च नमो वृद्धाय च संवृध्वने च नमो अग्रजाय च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्रयाय
च सेभ्याय च नम ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वेभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धिराय च नमः सोऽभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो मन्याय च गच्छाय च नमः श्रवाय च प्रतिश्रवाय च नमः आदुषेनाय च सुरथाय च नमः शूराय च वविन्दते च नमो वर्मिने च रोचने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्टवे च प्रभृताय च नमो दूताय च प्रहिताय च नमो निशङ्किने च सुधिमते च नमस्तीक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च वध्याय च नमः कात्याय च दीप्याय च नमः सोऽभ्याय च रस्याय च नमो नाभ्याय च वैशन्ताय च बाह्कोऽभ्याय च वड्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च युक्त्याय च नमः ईश्वर्याय च तप्याय च नमो वात्याय च रेस्मिराय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीरसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च यस्कराय च नमः शिवाय च शिवधराय च नमस्तीर्थ्याय च गौर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः नार्याय च लाद्याय च नमः शिष्याय च मेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रबध्याय च नमः किगोशिलाय च क्षयनाय च नमः कवर्धिने च कुलस्तरे च नमो गोष्ठ्याय च कृष्ट्याय च नमः स्थल्याय च गेह्याय च नमः काव्याय च गस्पदेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पापुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लभ्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्याय च वर्णसत्याय च नमो बगुरमानाय च भिक्षते च क्षिदते च प्रक्षिदते च नमो भक्तिरितेभ्यो देवानागोहृदयेभ्यो नमो विक्षेणकेभ्यो नमो विजन्वत्तेभ्यो नमः निरहतेभ्यो नमामि भक्तेभ्यः ग्रापे अन्धदस्पदे दरिद्रन्नीललोहिता येषाम् पुरुषाणाम् येषाम् पशूनाम् माभेर्मा रोगो येषाम् किञ्चन ममतो याते रुद्रशिवा तनोः शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे दयानो मृणजीवसे इमाको रुद्राय तमसे कवर्तिने क्षयत्वीराय प्रभरामहे मतिम् यथा नश्यमदद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृणानो रुद्रोदरो मयस्कृति क्षयत्वीराय नमसा विधेमते यच्छञ्जलोस्तमनुराय जय पितादरस्यामतवरुद्रप्रणीतौ मानो महान्तबुधमानार्भगन्नानमुक्षन्तबुधमानमुक्षितम् मानोवधेष्पितरम् मोदमातरम् प्रजामानस्तनुवो रुद्रनीरिषः मानस्तोकेतनये मानायुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमदाविदेमते पालात्ते गोग्नौतमोरुशक्ते क्षयद्वीराय तुम् नमस्तेतेऽस्तु रक्षाजनोऽधितदेव ब्रूह्यता जनः शर्म यच्छद्विवरः स्वहे श्रुतम् गर्तसदञ्जुवानम् मृगन्न भीममुपहत्तमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेना परिणो रुद्रस्य हेतरवृणक्तु परित्रेषस्य दुर्मतिरघायोः अवस्थिरामगवध्यस्तनुष्वमेत्वस्तोकाय तनजाय मृळजा नीडस्तमशिवतमशिवो नः सुमना भव परमे वृक्षाय सन्निधाय कृत्तिम् वसानादरपिनाकम् बिभ्रदागहि विगिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगो हेतयोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रदा बाहवोस्तव हेतयः सा सामीशानो भगवः पराचीनामुखाकृते सहस्राणि सहस्रशो ये रुद्रादिभूम्याम् तेषामो सहस्रयोजने पतन्वानि तन्मसे अस्मिन् महत्यर्नवेऽन्तरिक्षे भवादि नीलग्रीवास्य निकण्ठा सर्वाथा क्षमाचराः नीलग्रीवास्य निकण्ठादिमगो रुद्रा उपस्थिताः हे वृक्षेषु लस्मिञ्जरा नीलग्रीवा विलोहिताः हे भूतानामधिपतयो विशिखादक्कवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु विमतो जनान् ये पथाम्बधिरक्षजैरवृधाय व्युतः ये तीर्थानि प्रचरन्ति सुखावन्तो निषङ्गिनः ये एतावन्तश्च भूयागोधश्च दिशो रुद्राभिः स्थिरे तेषामो सहस्रयोजने पतन्वानि तन्मसे
नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे दिविरेषामन्नं वातो वरजमिदव तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेशेर्दशो देशेर्दशोर्ध्वास्तेभ्यो नमस्ते न मृणयन्तु तेनं विस्मोजश्च नोद्वे स्थितं बोधिम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यवोषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु शान्तिः शान्तिः दीते सहस्रमयितं भाषा मृत्योमर्त्याय हन्तहे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरधिरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ एकाच मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मयेकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मयेकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मयेकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चाभिजश्च क्रतुश्च शुभश्च मूर्धा च व्यष्टिश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हर नमः पार्वतीपतये हर हर महादेव हर ॐ कालहर दुःखहर दारिद्र्यहर सर्वपापहर ॐ हर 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 स्नानं समर्पयामि स्नानानन्तरं ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि रुद्राय नमः आभरणं समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकरणाय नमः अक्षतान् समर्पयामि बलविकरणाय नमः बिल्वदलं समर्पयामि बलाय नमः धूपमां धूपं परिकल्पयामि धूपं बलाय नमः धूपमाग्रापयामि बलप्रमथनाय नमः दीपं दर्शयामि सर्वभूतदमनाय नमः नैवेद्यं ॐ भूर्भुवः स्वाहा चोदयातु सत्यं वर्तेन वर्धितामि अमृतमस्तोमतो वस्त्रमचिमामहे स्वस्वामिने नमः अमृतं निवेदयामि ॐ प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानमस्तु प्रक्षालनं शुद्ध आचमनीयं समर्पयामि मनोन्मनाय नमः ताम्बूलार्थे पुष्पं समर्पयामि ॐ मघोरेभ्यो दघोरेभ्यो घोरघोरतेभ्यः सर्वेभ्यो सर्वधर्मेभ्यो नमस्ते रुद्ररूपेभ्यः कर्पूरनीराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि रक्षान् धारयामि हर नमः पार्वतीपतये हर हर महादेव हर तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इति मन्त्रपुष्पाञ्जलिं समर्पयामि ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शुभोमेन अस्तु शताशुभम् आत्मप्रदक्षिणनमस्कारान् समर्पयामि भवानि देवाय नमः सर्वाय देवाय नमः ईशानाय देवाय नमः पशुपतेर्देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महादेव देवाय नमः भवस्य देवस्य पत्नी नमः शर्वस्य देवस्य पत्नी नमः ईशानस्य देवस्य पत्नी नमः पशुपतेर् देवस्य पत्नी नमः रुद्रस्य देवस्य पत्नी नमः उग्रस्य देवस्य पत्नी नमः भीमस्य देवस्य पत्नी नमः महतो देवस्य पत्नी नमो नमः अनेनां महन्यासपूर्वक एकादशरुद्रमालाभिषेचनेन भगवान् सर्वात्मकादर्वंशी परमेश्वरः सुप्रीणातु परमेश्वरार्पणमस्तु हर नमः पार्वतीपतये हर हर महादेव हर आत्मात्मं गिरिजामतिः सहजराः प्राणाः शरीरं गृहं पूजाते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधिस्तोत्राणि दुर्वागिरः यद्यत्कर्म करोमि तत्तदखिलं शम्भो तवाराधनं करचरणकृतं वा कर्म वा कायजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतच्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो हर नमः पार्वतीपतये हर हर महादेव हर ॐ सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः
ధర్మస్య జయోస్తు అధర్మస్య నాశోస్తు ప్రాణిషు సద్భావనాస్తు విశ్వస్య కళ్యాణమస్తు గవాం సంరక్షణమస్తు సంస్కృతస్య అభివృద్ధిరస్తు లోకాః సమస్తాః సుఖినో భవంతు సర్వే జనాః సుఖినో భవంతు సనాతన ధర్మాభివృద్ధిరస్తు భారతదేశస్యాభివృద్ధిరస్తు హర నమః పార్వతీపతయే హర హర మహాదేవ హర